यवयस्तेन मूर्म्ये अधानः सुतरा भवा। उपमापेपि शक्तमः कृष्णं व्यक्तमस्तिदा वृषोरुणे वो यातया। उपते माहिवाकरं वृणीष्वदोहितर्दिवः दादृशोमन्न जिज्ञुषे आरात्रिपार्थिवं रजः पितरः प्रायुधामभिः दिवसतां सुबृहति वितिष्ठस आद्वेषं वर्तते तमाः। एते रात्री नृचक्षसो युक्तासो नवतिर्नवा अशीतिस्तन्त्वष्टा उतो ते सप्तसप्ततिः। रात्रीं प्रपद्ये जननीं सर्वभूतनिवेशनीं भद्रां भगवतीं कृष्णां विश्वस्य जगतो निशां संवेशनीं संयमनीं ग्रहनक्षत्रमालिनीं प्रपन्नो शिवां रात्रीं भद्रे पारमशीमहि भद्रे पारमशीमय्यो नमः। स्तोष्यामि प्रहतो देवीं शरण्यां बहृजप्रियां सहस्रसंहितां दुर्गां जातवेदसे सुनवाम सोमम्। शान्त्यर्थं तद्विजातीनां ऋषिभिः सोमपाश्रिताः ऋग्वेदे त्वं समुत्पन्ना राधीयतो निदहाति वेदाः। ये त्वां देवि प्रपद्यन्ति ब्राह्मणां हव्यवाहनीम् अविद्या बहुविद्या वासनः पर्षदति दुर्गाणि विश्वा। ये अग्निवर्णां शुभां सौम्यां कीर्तयिष्यन्ति ये द्विजाः तान् तारयति दुर्गाणि नावेव सिन्धुन्दुरितात्यग्निः। दुर्गेषु विषमे घोरे सङ्ग्रामे रिपुसङ्कटे अग्निचोरनिपातेषु दुष्टग्रहनिवारणे दुष्टग्रहनिवारण्यो नमः। दुर्गेषु विषमेषु त्वं सङ्ग्रामेषु वनेषु च मोहयित्वा प्रपद्यन्ते तेषां मे अभयं कुरु तेषां मे अभयं कुर्वो नमः। केशनीं सर्वभूतानां पञ्चमीं चितनाम च सामां समान्निशां देवीं सर्वतः परिरक्षतु सर्वतः परिरक्षत्वो नमः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं करं फलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसे नमः सुतरसे नमः। दुर्गा दुर्गेषु स्थानेषु शन्नो देवीरभिष्टये य इमं दुर्गास्तवं पुण्यौ रात्रौ रात्रौ सदा पठेत। रात्रिः कुशीकस्तो भरिरात्रिर्वा भारद्वाजी रात्रिस्तवं गायत्रम् य इमं सूक्तं जपे नित्यं तत्कालमुपपद्यते। उलोकयातुं शुचुलोकयातुं जहिष्वयातुमुतकोकयातुं सुपर्णयातुमुतकुद्रयातुं दृढदेव प्रमरुणरक्ष इन्द्र पिशङ्गवृष्टिमं वृणं पिशाचीमिन्द्र संरूणा।